नमस्ते प्रिय प्रेक्षकाः। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। छत्तीसगढ़ राज्ये बिलासपुर नगरे रेल रथ्यायां वस्तुयानं यात्रिकाणां यानं च मिथः सञ्जात संघर्षे 6 जनाः मृताः। मंगलवारे सायंकाले बिलासपुर काटनी रथ्यायां जयराम नगर रेल निस्थानस्य समीपे एव यानयोः परस्पर संघर्षणं सञ्जातौ आसन्। एक रेल्यानरथ्यायां पुरोगच्छन्तः वस्तुयानस्य उपरि शीघ्रजवेन आगतं यात्रिकायानमेव समट्टयत्। सङ्घटनस्य आघाते यानस्य प्रथमश्रेणीकक्षाः परिपूर्णतया भिन्नाः आसन्। संभवात् परम् अस्यां रथ्यायां यानानां गमनागमनानि स्थगितानि एव वर्तन्ते। बहूनि यानानि इतरैः मार्गेषु अचालयन्। सिग्नल् संविधानं च पूर्णतया छिन्नमासीत्। एतदर्थम् अन्वेषणं प्रख्याप्य छत्तीसगढ़ सर्वकारः एतद् दुरन्ते अगाधदुःखं प्रख्यापयन् छत्तीसगढ़ मुख्यमंत्री श्री विष्णुदेव साई मृतानां परिवाराणां कृते 10 लक्षं रूप्यकाणि, व्रणितानां 5 लक्षं रूप्यकाणि, अल्पव्रणितानां 1 लक्षं रूप्यकाणि च प्रख्यापयति स्म। भारतवित्तमेखलायाम् इदं प्रथमतया 100 लक्षं कोटि रूप्यकाणां व्यापारमूलं सम्पाद्य SBI संघः। अन्ताराष्ट्रतले मत्सरशेषियुक्तान् वित्तालयान् स्रष्टुं केन्द्रसर्वकारस्य नवनिर्णयपश्चात्तले अस्य लाभस्य महत् प्राधान्यमेव वित्तविपण्यां कल्प्यते। आहत्य SBI वित्तालयस्य ऋणदानं 12.7% वर्धापयित्वा 44.2 लक्षं कोटि रूप्यकेषु आगतमस्ति। SBI वित्तालयस्य निक्षेपाणि च 9.3% वर्धयित्वा 55.9 लक्षं कोटि रूप्यकेषु च प्राप्तानि सन्ति। धन्यवादः।